हरि बोला हरि हरि बोला हरि हरि बोला योगिनश्चैन पश्यन्तात्मानवस्थितं जग्नो प्राकृतात्मानो नैन पश्यन्ति चेतसः गदादित्वं गतं तेजो जगदभासयतेऽखिलं यच्छं रामसि यच्चाग्नो तत्तेजो विद्धि मामगौ गामाविश्वच भूतानि धारयामहमोजसा उष्णामीचौषधिः सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधं सर्वश्च चाहं हृदि सन्निविष्टो मतस्पति ज्ञानपपोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तकृद्वेदविदेव चाहं द्वावैवो पुरुषो लोके